सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। काचित् महिला जीवने निरन्तरं कष्टम् अनुभवति स्म। एकस्य कष्टस्य अनन्तरम् अपरं प्राप्यते स्म। अतः नितरां खिन्ना सा कदाचित् स्वपितामहीम् अवदत्, अहो, अहं तु एतेभ्यः कष्टेभ्यः नितरां त्रस्ता अस्मि। एतादृशेन जीवनेन किम्? एतस्मादपि आत्महत्या एव वरम् इति। पितामही तां पाकशालां नीतवती। तत्र चुल्लीत्रयस्य उपरि समानाकारकाणि पात्राणि स्थापयित्वा त्रिषु अपि चषकत्रयमितं जलं स्थापितं। त्रिषु अपि समानतया अग्निः प्रवर्तितः। ततः एकस्मिन् पात्रे गुञ्जनकम्, अपरस्मिन् पात्रे अण्डम्, अन्यस्मिन् काफ़ीबीजानि च स्थापितानि तया। किञ्चित् कालानन्तरं चुल्लीषु स्थितः अग्निः निवारितः। त्रिषु अपि पात्रेषु स्थितानि वस्तूनि परीक्षस्व इति अवदत् पितामही। तरुणी पात्रस्थानि वस्तूनि स्पृष्ट्वा तेषां स्वरूपं ज्ञात्वा अवदत्, मया किमपि न अवगतमेव। विशिष्टं तत्त्वं निहितमस्ति अत्र। तिसृषु अपि चुल्लीषु जलम्, अग्निः च समानतया आसीत्। तापनकालः अपि आसीत् समानः, किन्तु एकैकस्मिन् अपि वस्तूनि जातः परिणामः तु विभिन्नः। तरुणी कुतूहलेन पितामह्याः मुखं पश्यन्ती स्थितवती। पितामही कथनम् अनुवर्तितवती। प्रथमे पात्रे स्थितं गृञ्जनकं तापं प्राप्य मृदु अभवत्। पूर्वं तु तत् कठिनम् आसीत्। द्वितीये पात्रे स्थितस्य अण्डस्य आवरणं पूर्वं तु स्पर्शमात्रेण अपि भङ्गं प्राप्तुम् अर्हम् आसीत्। तापानन्तरं तु तत् सुदृढं जातम्। तृतीये पात्रे स्थितानि बीजानि तु स्वस्य रूपमेव परिवर्त्य जले अपि तदेव रूपम् उत्पादितवन्ति। एवं त्रिविधानि अपि वस्तूनि त्रिप्रकारकं तत्त्वं स्मारयन्ति इति। एतस्मात् सा तरुणी अवगतवती, कष्टे प्राप्ते धैर्यच्युतिप्राप्तिः न उचिता। कष्टकाले दृढतां प्राप्य कष्टं धैर्येण सम्मुखीकरणीयम्। कष्टं सम्मुखीकृत्य कालानुगुणतया आत्मनि परिष्कारम् आनीय अन्येषु अपि तादृशस्य गुणस्य आनयनाय प्रयासः तु उत्कृष्टः व्यवहारः इति। महत् अपि तत्त्वं सामान्येन व्यवहारेण ज्ञापितवतीं पितामहीं कृतज्ञताभावेन दृष्टवती तरुणी।